परमात्मने नमः। श्रीमद्भगवद्गीता अथ राजशोत्र्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्ताः स्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां योगतमाः। श्रीभगवानुवाच मय्यवेश्य मनो ये मां उपासते श्रद्धया परयोपेताः ये मे भूततमामताः। तत्क्षामनित्येषम् अव्यक्तं पर्युपासते ये सर्वत्रमचिन्त्यं च कूटं समतलं ध्रुवम्। संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। तेषाम् अव्यक्तं तत्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। एतत् सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्यैव योगेन मां ध्यायन्तु उपासते तेषामहं समुद्धर्तः मृत्युसंसारसागरात् भवानि रचनार्पान्त मय्यावेशितचेतसाम्। मय्येव मनः आदस्व अविबुद्धिं निवेशय विशिष्य मय्येव अतिबुद्धिर्मनः संशयः। चित्तं समाधातुं शक्नोषि मयि स्थिरम् अभ्यासयोगेन तत् मामिच्छापुं धनञ्जय। अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव। मपतिमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि।